अग्रे गच्छ अग्रे गच्छ। माते वयं समीपे इति मम अन्नम् अस्ति वा अन्नं ददातु। मम समीपे अन्नं नास्ति। अग्रे गच्छ अग्रे गच्छ। अन्नं नास्ति किञ्चित् पुरातनानि वस्त्राणि सन्ति वस्त्राणि ददातु। मम समीपे वस्त्राणि अपि नास्ति। अग्रे गच्छ अग्रे गच्छ। यदि भवत्याः स्वयं समीपे वस्त्राणि नास्ति किञ्चित् धनमस्ति वा धनं ददातु। अयि भो कतिवारं वदामि मम समीपे धनं नास्ति मम समीपे वस्त्राणि नास्ति मम समीपे अन्नं नास्ति। अयि भो यदि भवत्याः स्वयं समीपे अन्नं नास्ति धनं नास्ति वस्त्राणि नास्ति भवत्याः स्वयम् अत्र किं करोति? मया सह चलतु। अयि भो